नित्याय नमः नित्योत्थाय नमः नित्यानन्दाय नमः पुराध्यक्षाय नमः निर्विकल्पाय नमः निरञ्जनाय नमः ब्रह्मणे नमः बलिमलयाय नमः वरारोहाय नमः यशस्विन्ये नमः सुन्दराय नमः उदाराङ्गाय नमः हरिण्ये नमः हेममालिन्ये नमः धनधान्यगर्भे नमः सिद्धये नमः श्रेणसौम्ये ओम नमो भगवते वासुदेवाय अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे నీవే నారాయణ రాతవు నీవే
एवं वेद लोकामायतनं वेद आयतनवान् भवति आभवते संवत्सरस्यायतनौ आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येवतिष्ठति